ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिविसीदसादनम् ॐ श्रीमहागणाधिपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अथात पञ्चाङ्गरुद्राणां न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवः सुवः ॐ नमस्ते रुद्रमण्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात ईशः शिवतमा शिवं बभूवते धनुः शिवाशरव्याय तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवः सुवः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतः सोमस्य सूर्यस्य सर्वलिङ्गग्स्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवः सुवः ॐ शिं अपयितु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनस्सीयतागुं रयिः सचतान्नस्य चीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवः सुवः ॐ वां प्राणानां ग्रन्थिरशिरुद्रोमा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्त्य तं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवः सुवः ॐ यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवः सुवः
ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्दिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः ॐ नमो भगवते रुद्राय ॐ पूर्वमुखाय नमः ॐ भूर्भुवः सुवः ॐ मम् अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कालाबभ्रवराञ्जनद्युतिनिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्घीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ व्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवः सुवः ॐ शिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेणप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय शिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवः सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवः सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वाह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायुव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः न रुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः या ते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिदुर्दुरो न सतो नु सद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकय्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्या नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च
कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भवा मुखाय नमः नीलग्रीवास्सितिकण्ठाः शर्वा अधः क्षमाचराः तेषागं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवास्सितिकण्ठादिवगुं रुद्र उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीर्वस्तोकायतनयाय मृडया मणिबन्धाभ्यां नमः एतेर्दानि प्रचरन्ति सृकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आबुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमसि वो नः सुमना भवा परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः ये भूतानामधिपतयो विशिकासक्कबद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विबध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवः सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततदन्वापिनाकहस्तकृत्तिवासा जानुभ्यां नमः सगुं सृष्टस्य सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिता विदस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पथां पतिरक्षय ऐलवृदा यौयुधः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः
अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहेगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वमुपयोरात्नि ओर्ध्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय भटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायेति नमस्कारान्यसेतु ओं मूर्ध्न्यै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्भ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामिश्रः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः ओम अस्य श्री हंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अंगुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसों मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों सिकायै वषटो हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटो हंसः अस्त्राय पटो भूर्भुवस्वरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालय प्रोक्तो जीवो देवः सनातनः त्यजेदज्ञनिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादंसो नाम सदाशिवः एवन्यासविधिं कृत्वा ततः सम्पुटमारवेत् ओं भूर्भुवस्सुवः ॐ ॐ त्रातारमिन्द्रमपितारमिन्द्रगुं हवे हवे सोहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रगुस्वस्ति नो मघवादात्मिन्द्रः ओं नमो भगवते रुद्राय ॐ ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाजश्रेष्ठाः यजिष्ठो वर्णितमस्सोऽसु चानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो ओं नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ ॐ सुगन्धपन्थमभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां ओं नमो भगवते रुद्राय ॐ ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमित्यस्तेन स्येत्यान्तस्करस्यान्वेषीं
अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निर्दिग्भागे निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणे हवोद्रुसगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियद्यस्यतनीभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहीं इन्द्राणी देवी सुभगा सुपत्नीं ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जन्वमवसे होमये वयं पूषाणो यदा वेदसामसद्वृधे रक्षिता परदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां अस्मे रुद्रामेहना पर्वतासो पुत्रहत्ये बरहूतौ शजोषाः यस्यं सते स्तुपते धायि वज्र इन्द्रज्येष्ठा अस्मा भवन्तु देवाः ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवीभवारुक्षरा निवेशनीं यच्चाणशर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुवेणुचक्रं पुरुहूतमिन्द्रगुस्वस्ति नो मघवादात्मिन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाशिष्ठाः यजिष्ठो वह्नितमः सोऽशुषाणो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वगन्नपन्थामवयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निर्दिग्भागे मुखस्थाने निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः
अहेडमानो वरुणे हवोद्रुसुगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गम् ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियद्यस्यतिनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व यूयं पादस्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च उयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तौ असीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तैं ॐ उत्तरदिग्भागे जर्रस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो उत्त्रहत्ये बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवान् वृक्षरानिवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादयोस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि मा माहि गुंसीः ॐ नमो भगवते रुद्राय अं ॐ भूर्भुवस्वरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय आं ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यं स्वात्रोऽसि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय यं ॐ भूर्भुवस्वरो मूर्ध्न्यस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यीं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्वरों ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिकसिकवीरौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्वरों नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अंगारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहि गुंसीः
ఓం నమో భగవతే రుద్రాయ ఓం ఓం భూర్భువస్వరోం కర్ణయోస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం రుం అవస్యురసిదువస్వా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ రుం ఓం భూర్భువస్వరో ముఖస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం రూం స్యంద్యూరసిమార్జాలీయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ రూం ఓం భూర్భువస్సువరోం కంఠస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం రుం సమ్రాడసకృశాణో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ రుం ఓం భూర్భువస్సువరోం బాహువోస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం రూం పరిషద్ధ్యోసి పవమానో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ రూం ఓం భూర్భువస్సువరో హృదయస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఏం పృథక్వాసి నమస్వా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఏం ఓం భూర్భువస్సువరోం నాభిస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఐం అసమృష్టోసి హవ్యసూదో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఐం ఓం భూర్భువస్సువరోం కటిస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఓం ఋతధామాసి సువర్జ్యోతి రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఓం ఓం భూర్భువస్సువరోం ఊరుస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం ఔం బ్రహ్మజ్యోతిరసి సువర్ధామా రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ ఔం ఓం భూర్భువస్సువరోం జానుస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అం అజో ఓస్యేకపాద్రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ అం ఓం భూర్భువస్సువరోం జంగాస్థానే రుద్రాయ నమః ఓం భూర్భువస్సువః ఓం అహం అహిరసి బుధ్నయో రౌద్రేణానీకేన పాహి మా ఆగ్నే పిపుర్హి మా మాహి గుంసీః ఓం నమో భగవతే రుద్రాయ అహ ఓం భూర్భువస్సువరోం పాదయోస్థానే రుద్రాయ నమః త్వగస్తిగతై సర్వపాపై ప్రముచ్యతే సర్వభూతేషు పరాజితో భవతి తతో భూతప్రేతపిశాచబద్ధబ్రహ్మరాక్షసయక్షయమదూత శాకినీ డాకినీ అగ్నిసర్పస్వాపదశత్రుతస్కరజ్వరాద్యుపద్రవజోపఘాతాः సర్వే జ్వలంతం పశ్యంతు మాం రక్షन्तు యజమానం రక్షन्तు సకుటుంబానాం రక్షन्तు సర్వాన్ మహాజనాన్ రక్షन्तు ఓం మనోజ్యోతిర్హృదామాజ్యం విచ్ఛిన్నై యజ్ఞగుం సమిమం దదాతు బృహస్పతిస్తనితామిమన్నో విశ్వే దేవ ఇహ మాదయంతాం గుహ్యాయ నమః అభో ఓద్యగ్నిః సమిధామిద జనానాం ప్రతిదేనుమివాయతి ముషాసం యః వా ఇవ ప్రవయాముజ్జిహానా ప్రవానవస్య స్రతేనాకమచ్చాం నాభ్యై నమః అగ్నిర్మూర్ధా దివక్కగుత్పతి పృథివ్యా అయం అపాగుం రేతాగుం సజిన్వతీం ఋతయాయ నమః మూర్ధానందివో అరతిం పృథివ్యా వై ఈశ్వానరమృతాయ జాతమగ్నిం కవిగుం సమ్రాజమదితిం జనానామాసన్నాపాత్రం జనయంత దేవాః కంఠాయ నమః మర్మాణి తే వర్మభిశ్చాదయామి సోమస్త్వా రాజావృతేనాభివస్తాం ఉరోర్వరీయో వరివస్తే అస్తు జయంతం త్వామనుమదంతు దేవాః ముఖాయ నమః జాతవేదా యది వా పావకోసి వైశ్వానరో యది వా వైద్యుతోసి సంప్రజాభ్యో యజమానాయ లోకం ఓర్జం పుష్టిం దదద్భ్యావుస్వాం శిరసే నమః ఓం బ్రహ్మాత్మన్ వద సృజతాం తదకామయతాం సమాత్మనాపద్యేయేతి ఆత్మన్నాత్మన్ ఇత్యామంత్రయతాం తస్మై దశమఘుం హూత ప్రత్యశృణోతు సదశహూతో భవతు దశహూతో హవై నామైషః తం వా ఏతం దశహూతగుం సంతం దశహూతేత్యాశిక్షతే పరోక్షేణ పరోక్షప్రియాయ వహి దేవాః ఆత్మన్నాత్మన్ ఇత్యామంత్రయతాం
तस्मै सप्तमगुं हूत प्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहोतगुं सन्तं सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्यित्या मन्त्रयतां तस्मै षष्ठगुं हूत प्रत्यशृणोतु स षड्डूतो भवतु षड्डूतो ह वै नामैषः तं वा एतगुं षड्डोतगुं सन्तं षड्डोतेत्याशिक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्यित्या मन्त्रयतां तस्मै पञ्चमगुं हूत प्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्यित्या मन्त्रयतां तस्मै चतुर्दगुं हूत प्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्होतगुं सन्तं चतुर्होतेत्याशिक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तमब्रवीतो त्वं वै मे नेदिष्टगुं हूत प्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागुश्चतुर्होतार इत्याचक्षते तस्माशुश्रूषपुत्रानागुं हृद्यतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः। ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ते यः संयतमनुसयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विददेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुतो मुतचेतो दृजश्च यज्ज्योतिरन्तर्मृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रचस्सामययोगं स यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरै यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैयत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनस्सिव सङ्कल्पमस्तु अचिञ्च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु एकाच दशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं च अद्भुतं च न्यद्भुतं च तन्मे मनस्सिव सङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्टकास्तगुं शरीरं तन्मे मनस्सिव सङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्सिव सङ्कल्पमस्तु यस्त्यैतं धीरा आपुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमं जौराकाशं तन्मे मनस्सिव सङ्कल्पमस्तु परात्परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनस्सिव सङ्कल्पमस्तु परात्परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो देशस्तन्मे मनस्सिव सङ्कल्पमस्तु
या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टन्तनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता तन्मे मनः शिवसङ्कल्पमस्तु कैलासकरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पात् सम्बाहुभ्यान्नमति सम्पतत्रैद्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुत मानो अद्भकं मानवुक्षन्तमुत मानवुक्षितम् मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रं रीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् उद्गरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवह सबुध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते पशुशय्यस्य देवाः यस्य छायामृतयस्य मृत्यः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीघुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ओ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्वशेषणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वमुदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतो शासनानशने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीराज्यं ग्रीष्म यद्मस्य रद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायज्ञन्तन्वाणाः
अपद्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्यारुषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुच्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्तां एके चोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कथिथा व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्यद्वैस्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिचश्चतस्रः तमेवं यद्वानमृत इह भवति नान्यः पन्थ अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। ओ नमो भगवते रुद्राय पुरुषसूक्तगुं शिरसे स्वाहा। ॐ अद्य सम्भूत पृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधिं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम्। ओ नमो भगवते रुद्राय उत्तरनारायणगुं शिखायै वषट्। ॐ आशुस्सिशानो वृषभो न युग्मो घना गणः क्षोभनसर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्णुना युत्कारेण दुश्यवनेन दुष्णुना तदिन्द्रेण जयतसः सहद्वैयुधो नरहिषुहस्तेन वृष्णां सहिषुहस्तैः शनिसङ्गिभिर्वसे सग्गुःषष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि सोमपा बाहुषद्योर्ध्वदन्वा प्रतिहिताभिदस्तां बृहस्पते परिधीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रपञ्चन् सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रविदं गोविदं वज्रबाहुं जयन्त वज्रप्रमुणन्तमोजसां युमगुं स जाता अणुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं प्रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रतमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्यवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः
देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं सद्दवग्रम् महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्तनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रदानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दुस्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्म सगुंसिता गच्छामित्रान् प्रविश महिषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्तां गुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विसिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु ॐ असुरा न जयन्तद प्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातुव्यां जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति विरदं दश अक्षरा विराट् विराज्येमौ लोकौ विदुतावनयोर्लोकयोर्विदृत्या दशो अधो दश अक्षरा विराडन्नं विराट् विराज्येवानाद्ये प्रतिष्ठत्यस दिववा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ओ नमो भगवते रुद्राय आशुस्सिशानो अप्रतिरथं कवचायहुम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीया यतस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्रस्राम्बिकयां तञ्जुजस्वभेषजङ्गवेश्वाय पुरुषाय भेषमदो अस्मभ्यं भेषजगुं सुभेषजयदासते स्वगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवं त्र्यम्बकं यदा न श्रेयसक्करद्यदानो वश्यसक्करद्यदानः पशुमतक्करद्यदानो विवसाय यातु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानृत्योर्मुक्षीयमामृतातु येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततदन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रान्निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वदयते एककपाला भवन्ति एकधैव रुद्रन्निर्वदयते नाभिगारयति यदभिगारयेतु अन्तरवचारुणगुं रुद्रं कुर्यातु एकोल्मुखेन यन्ति तद्विरुद्धस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव रुद्रं निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्यं द्विष्यातु यमेव द्वेष्टि तमस्मै पशुर्निर्दिशते यदि न द्विष्यातु आकुस्ते पशुरिति ब्रूयातु न ग्राम्यान् पशून् हिनस्ति नारण्यानु चतुष्पदे जुहूति एष वा अग्नीनां षड्विशो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्याम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्ति यगुं हिनस्ति तयैवैनगुं सह शमयते बेहजङ्गव इत्याह यावन्त एव ग्राम्या पशवः तेभ्यो बेहजं करोति अव आम्बरुद्रमदिमहीत्याह आशिषमेवैतामास आस्ते त्र्यम्बकयजामह इत्याह
मृत्योर्मुक्षीयमामृतादिति वावै तदाह उत्किरन्ते भगस्य लेप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रबाघ इत्याह निरवत्यै अप्रतीक्षमायन्ते अपः परिषिञ्चते रुद्रस्यान्तरहित्यै प्रवायेते यस्माल्लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ते आदित्यं चरुं पुनरेत्य निर्वपते यं वा अदितिः अस्यामेव प्रतितिष्ठन्ते बिभ्राड्बृहत्पिपतु सौम्यै मद्वायुर्ददद्यज्ञपतावविहृतम् वातजोतो यो अभिरक्षतित्मना प्रजापुपोष पुरुदा विराजते ओ नमो भगवते रुद्राय प्रतिपुरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो महोदिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याचङ्गयस्त्वं पूषा विदतपाशिनुत्मना आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्ते मातुः सुरबाबुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमद्य यद्दः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामयुधामगुह्यां स आयुरागा सुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन् सद्यो जज्ञानो विहीमिद्दो अख्यदारोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्कामग्ने तवोत्यस्यामरयुगुं रयुवस्सु वीरम् अस्यामवाजमपि वाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्ठभारताग्नेऽद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नदद्भिर्यविष्टः पावकपुरुतमपुरोरि प्रदोर्यग्निरनुयाति पर्वन्नो आयुष्टे विश्वतो दयदमग्निर्वरेम् आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्वगुं सुवामिते आयुर्द अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधे घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यत जातवेदो विशर्षणे अग्ने जनामि सुष्ठितिं दिवस्परिप्रथमं यज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सृमणा अजस्रमिन्दानयेनञ्जरते स्वादीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मव्रियावद्यौ द्रुदर्शमायुश्रिये रुचानः अग्रुतमृतो अभवद्वयोभिर्यदेनं द्यौरयनयः सुरेताः आयदिशे नृपतिन्ते जानुःशुचिरेतो निशक्त्यं द्यौरभीके अग्निस्यद्दमनवद्ययुवानग्स्वादियं जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामृद्युम्नस्य प्रासहारयिं विश्वायच्छर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विदेयमाग्नये वद्माहि सूनो अस्यद्मसद्वाचक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृक्षेक्षे स्यन्तः अग्न आयोगिंसि पवस आशुवोर्जमि सञ्चनः आरे भादस्वदुच्चुनाम् अग्ने पवस्वस्वपा अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोषिषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षिचां सनः पावकदीदिवोऽग्ने देवागुम् इहावः उपयज्ञगुं हविश्चनः
अग्निः शुचिव्रतमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने सुषयस्तव शुक्रा भ्राजन्त ईरते तव ज्योतिगुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं वृक्ष ईशिसे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिनुत्मना देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादश द्वादशेषु श्रयध्वं द्वादशत्रयोदशेषु श्रयध्वं त्रयोदशश्चतुर्दशेषु श्रयध्वं चतुर्दश पञ्चदशेषु श्रयध्वं पञ्चदश षोडशेषु श्रयध्वं षोडश सप्तदशेषु श्रयध्वं सप्तदश अष्टादशेषु श्रयध्वं अष्टादश एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसास्त्रयो विगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रयध्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरपत्मानवुत्तरसत्त्वानः यत्कामयदं जुहोमि तन्मे समृध्यताम् वयुग्स्यामपतयोरयीनाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय फटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदति दुर्धुरो न सतो नु सद्वरसदुत सब्जो मतसब्जा गोजारुतजा अद्रजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीन्द्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः ॐ यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूवां य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवहां सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवहां दृष्ट्या नमः ॐ महीध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपश्वासय पृथिवीमुदध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुवे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुरानमेनो भूयिष्ठान्ते नम भुक्तिं विधेमां पद्भ्यां नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्यास्ते स्वाहा याते अग्ने यासया रजासया हरासया तनोर्वरिशिष्टा गह्वरेष्टोग्रं वचो अपावधीन् त्वेषं वचो अपावधि गुस्वाहा
कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्र आकविशस्तावहं त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा दधां पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते ॐ शान्तिः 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 ॐ आराधितो मनस्येस्त्वं शुद्धैर्देवासुराधिभिः आराधया भक्त्या त्वाम् गृहाण महेश्वर आत्वा वहन्तु हरयः सचेतसश्वेतैरस्वैः सह केतुमद्भिः वाताजिरैर्बलवद्भिर्मनोजवैराया हि शीघ्रं मम हव्याय शर्वोम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवोम् ईशानमावाहयामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् रत्नसिंहासनं समर्पयामि सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः पाद्यं समर्पयामि भवे भवेनाति भवे भवस्व माम् अर्घ्यं समर्पयामि भवद्भवाय नमः आचमनीयं समर्पयामि ॐ वामदेवाय नमः स्नपयामि आप्यायस्व समेतु ते विश्वतस्वमवृष्णयं भवापायस्य सङ्गते ॐ आपो इष्टामयो भुवस्तानवोर्जय ददातनां महेरणाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हणः उशतीरिव मातरः तस्मारङ्गममवो यस्य क्षयाय जन्वदा आपो जनयदाचनः आप्यायस्व समेतु ते विश्वतस्वमवृष्णयं भवापायस्य सङ्गते दधिक्रावन्नो अकारिसञ्जिष्णो रस्वस्य वाजिनः सुरभिनो मकाकृत्प्रण आयोगं शितारिषतो शुक्रमसि ज्योतिरसितेजोषि देवो वत्सवितोत्पुनाद्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवातारुतायते मधुक्षरन्ति सिन्धवः माद्वीर्णः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुध्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः स्वादुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः याप्पलिनीर्या अपला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्जन्त्वगुम् असः गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्करेशिणे ईश्वरेघुं सर्वभूतानां तामियोपह्वये श्रियम् अतिथिर्देवा गन्धर्वा मनुष्या पितरोऽसुरास्तेषागुं सर्वभूतानां माता मेदिनी महती मही सावित्री गायत्री जगद्गुर्वी पृथ्वी बहुला विश्वा भूता कतमाकाया सा सत्येति मृतेति वसिष्ठः ॐ आपो इष्टामयो भुवस्तानवोर्जय ददातनां महेरणाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हणः उशतीरिव मातरः तस्मारङ्गममवो यस्य क्षयाय जन्वदाम् आपो जनयदाचनः ॐ नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्ठुप्छन्दः सङ्घर्षणमूर्त्यस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीमल्लिकार्जुनस्वामी देवता अनुग्रहसिद्ध्यर्थे रुद्रसूक्तवार अभिषेके विनियोगः ॐ नमः शम्भवे च अग्निहोत्रात्तने अङ्गुष्ठाभ्या नमः मयोभवे च दर्शपुरमासात्तने तज्जनेभ्या नमः नमः शङ्कराय च चातुर्मास्यात्तने मध्यमाभ्या नमः मयस्कराय च निरूढवसुबन्धात्मने अनामिकाभ्या नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्या नमः शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्या नमः नमः शम्भवे च अग्निहोत्रात्तने हृदयाय नमः
मयो भवे चातुर्पूर्णमासात्तने शिरसे स्वाहा नमः शङ्कराय चातुर्मास्यात्तने शिखायै वषटो मयस्कराय च निरूढभुजबन्धात्तने कवचाय हुं नमः शिवाय च ज्योतिष्ठोमात्तने नेत्रत्रयाय वौषटो शिवतराय च सर्वकृत्वात्तने अस्त्राय फटो भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ आपातारणपस्थलान्तभुवनब्रह्माण्डमाविस्फुरतु ज्योतिस्फाटिकलिङ्गमौलिसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनसन् रुद्रानुवाकाञ्जपन्नुध्यायेदेप्सतसिद्धये द्रौपदं विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहा भजितमृचा भासमाना भुजङ्गैः कण्ठे कालाः कवर्धाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षमाला सुललित उपसा स्याम्भवा मूर्तिवेदाः रुद्रा श्रीरुद्रसूक्तप्रकटिभुवानप्रयच्छन्तु सौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वशश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुगञ्च मे शयनञ्च मे शूषा च मे सुदिनञ्च मे ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु तन्वने बाहुभ्यामुत ते नमः यात ईशः शिवतमा शिवं बभूवते धनुः शिवाचरव्या या तव तया नो रुद्रमुडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहेगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणवतबभ्रुस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षश्रिता सहस्रशो वैशागुं हेडयीमहे असव्यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोर्ज्यां याश्च ते हस्तैषवपराता भगवो वपा अवतत्यदनुस्त्वगुं सहस्राक्षशिते शुधे निशीर्यशिल्याणां मुखा शिवो नः सुमना भवा विज्यं धनुः कपड्ढिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आबुरस्य निसङ्गतिः या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यैषुदिस्तवारे अस्मन्निधेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशभ्यः पशूनां पतये नमो
नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नपीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिने एस्तेनानां पतये नमो नमो निसङ्घिन श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृकाविभ्यो जिगागुं सद्यो मुष्णतां पतये नमो नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो नमो विष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमध्यो दन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नम उग्नाभ्यस्तृगुंहतिभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो घनपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रतिभ्यो रतेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारिभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च चितिकण्ठाय च नमः कवर्धिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्वने च नमो अग्र्याय च प्रथमाय च नम आशवे साजिराय च नमः शीघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जघन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वह्न्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुसेनाय च सुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निसङ्गिने शेषुधिमते च नमस्तेक्ष्णे सवे च युधिने च नमः स्वायुधाय च सुदन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च
नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः सिंहाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च कूल्याय च नमः पार्याय च पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरण्याय च प्रपथ्याय च नमः क्युगुंसिलाय च क्षयनाय च नमः कबद्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमानाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहितां येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चन ममतो या ते रुद्रशिवा तनोः शिवा विश्वाहभेषजीं शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रबलामहे मतिं यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडाणो रुद्रो तनोमयस्कृधि क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आराध्ये गोघ्नमुतपूरुषग्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यदा च नः शर्म यच्चद्विवरः स्तुह्यश्रुतं गत्तसदैयुवानं मृगन्नभीममुपहन्तु मुग्रं मृडाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुष्वमीड्वस्तोकायतनयाय मृडया मीडुष्टमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसीम् अस्मिन् महत्यर्नवेऽन्तरिक्षे भवा अधिं नीलग्रीवास्सितिकण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवास्सितिकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कबद्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलवृदा युयुधः ये तीर्धानि प्रसरन्ति श्रुकावन्तो निषङ्गिनः ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसीं नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिश्रवस्तेभ्यो दश प्रासेर्दश दक्षिणा दश प्रतीशेर्दशो देशेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टि तं वो जम्भे दधामि
श्रियम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुसुदन्वायो विश्वस्य क्षयति भेषजस्यां यक्ष्वा महेशौ मनसाय रुद्रन्नमोभिर्देवमसुरन्धुवस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एष जोयगुं शिवाभिमर्शिनः एते सहस्रमयुतं पाशा मृत्यो मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः जुम्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे शुश्च मे चित्तञ्च म आदीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलश्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंस च मे शरीराणि च मे जैष्ट्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्बश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तुषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपतं च म रुद्धं च म रुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुगञ्च मे शयनञ्च मे शूषा च मे सुदिनञ्च मे ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सग्दिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे जैत्रञ्च म औद्विद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कृतिश्च मे कूयवाश्च मेऽन्नञ्च मे कृश्च मे प्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे तपश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुदश्च म ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुष मे वसतिश्च मे कर्म च मे शक्तिश्च मे दश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्दश्च मे सोमश्च म इन्दश्च मे सविता च म इन्दश्च मे सरस्वती च म इन्दश्च मे पूषा च म इन्दश्च मे बृहस्पतिश्च म इन्दश्च मे मित्रश्च म इन्दश्च मे वरुणश्च म इन्दश्च मे त्वष्टा च म इन्दश्च मे धाता च म इन्दश्च मे विष्णुश्च म इन्दश्च मे शनौ च म इन्दश्च मे मरुतश्च म इन्दश्च मे विश्वेश मे देवा इन्दश्च मे पृथिवी च म इन्दश्च मे अन्तरिक्षञ्च म इन्दश्च मे द्यौश्च म इन्दश्च मे दिशश्च म इन्दश्च मे मूर्धा च म इन्दश्च मे प्रजापतिश्च म इन्दश्च मे अगुंसुश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च उपागुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे
माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीपतश्च मे हार्योजनश्च मे यज्ञश्च मे बलिश्च मे वेदिश्च मे धिष्ण्याश्च मे सुतश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरवश्च वरवाश्च मे धिसवणे च मे द्रोणकृतश्च मे वायुव्यानि च मे पोतवृश्च म आधवनीयश्च म आग्नेयेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे प्रोडाशाश्च मे पचिताश्च मे वृतश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेधश्च मे पृथिवी च मे ऋतश्च मे ऋतश्च मे द्यौश्च मे सक्वरीरङ्गुरयोदिशश्च मे यज्ञेन कल्पन्तामृक्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यविही च मे पञ्चविश्च मे पञ्चवी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यविही च मे पष्टवाच्च मे पष्टविही च मम वक्षा च मे वसा च मे रसवश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च मम आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागश्रोत्रैर्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वा यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मम एकविगुंचतिश्च मे त्रयोविगुंचतिश्च मे पञ्चविगुंचतिश्च मे सप्तविगुंचतिश्च मे नवविगुंचतिश्च मे एकत्रिगुंचश्च मे त्रयस्त्रिगुंचश्च मे चतस्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विगुंचतिश्च मे चतुर्विगुंचतिश्च मेऽष्टाविगुंचतिश्च मे द्वात्रिगुंचश्च मे षट्त्रिगुंचश्च मे चत्वारिगुंचश्च मे चतुश्चत्वारिगुंचश्च मेऽष्टाचत्वारिगुंचश्च मे वाजश्च प्रसवश्चापिजश्च कृतश्च शिवश्च मोर्धाशिव्यस्नियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता पदानि सुगुंसु सद्विश्वे देवासोक्तवाच पृथिवीमातर्माम् माहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवाम् अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्ग्यक्रामतो शासनानशने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीराज्यं ग्रीष्मयद्मस्य रद्धभिः सप्तास्यासन् परिधयः त्रिस्सप्तसमिधकृताः देवायज्ञं तन्वाणाः अपध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागुं च यज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हयज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्भ्यागुं शूद्रो अजायतां
चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता प्रस्ताध्यमुदा जहार चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च वत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणां तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः परुषदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्णफलेषु जुष्टां दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथिवी बहुला नवर्वी भवातोकायतनयाय चयोः विश्वारिणो दुर्गः जातवेदस्यन्दुन्ननावा दुरितातिपदिशीम् अग्ने अत्रिवन्मनसा कृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमास्तदस्तातु स नः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्च होता नव्यस्य सस्यं स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्वा गोभिर्जुष्टमयजो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेमां नाकस्य पृष्ठमपि संवसानो वैष्णवेन्लोक इह मादयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु। श्रीर्वच्चस्वमायुष्यमारोग्यमाभीधात्वमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। ॐ शान्तिः शान्तिः शान्तिः। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयातु। ॐ महादेव्यै च विद्महे श्रीभूशक्त्यै च धीमहि तन्नो नीला प्रचोदयात्। ॐ धन्वनागा धन्वनाचिञ्जयेम धन्वना तीव्रा समदो ओजयेम धनुष्यत्रोरपकामं कृणोति धन्वना सर्वा प्रदिशो ओजयेम। ॐ शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिश प्रदिश बुद्धिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयातु।
అసాధ్య సాధక స్వామిన్ అసాధ్యంతమకిం వధాం రామదూతకృపాం సింధో మత్కార్యం సాధ్య ప్రభో ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం త్వమస్మిన్ కార్యనిర్యోగే ప్రమాణం హరిసత్తమాం అనుమన్యత్నమాస్తాయ దుఃఖక్షయకరో భవ ఓం నిగృష్వైరసమాయుతైః కాలైర్హరిత్వమాపన్నైః ఇంద్రాయాహి సహస్రయుకు అగ్నిర్విభ్రాష్టివసనః వాయుశ్వేతశిఖదృకః సంవత్సరో విషువర్ణైః నిత్యాస్తేనుచరాస్తవ సుబ్రహ్మణ్యోగుం సుబ్రహ్మణ్యోగుం సుబ్రహ్మణ్యో ఓం శాంతి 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 ఓం నమో బ్రహ్మణే నమో అస్త్వగ్నయే నమ పృథివ్యై నమ ఓషధిభ్యః నమో వాచే నమో వాచస్పతయే నమో విష్ణవే బృహతే కరోమి ఓం శాంతి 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 ఓం సంత్వా సించామి యజుషా ప్రజామాయుర్ధనం చ ఓం శాంతి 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 ఓం చెన్నో మిత్రస్యం వరుణః చెన్నో భవత్వర్యమా చెన్న ఇంద్రో బృహస్పతిః చెన్నో విష్ణురుక్రమః నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఋతం వదిష్యామి సత్యం వదిష్యామి తన్మావతు తద్వక్తారమవతు అవతు మాం అవతు వక్తారం ఓం శాంతి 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 ఓం వామదేవాయ నమః స్నానం సమర్పయామి స్నానాంతరం శుద్ధ ఆచమనీయం సమర్పయామి ఓం జ్యేష్ఠాయ నమః వస్త్రం సమర్పయామి ఓం శ్రేష్ఠాయ నమః ఉపవీతం సమర్పయామి ఓం యజ్ఞోపవీతం పరమం పవిత్రం ప్రజాపతేర్యః సహజం పురస్తాతు ఆయుష్యమగ్రం ప్రతిముంచ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః ఓం రుద్రాయ నమః ఆభరణం సమర్పయామి ఓం కాలాయ నమః గంధం సమర్పయామి ఓం కలవికిరణాయ నమః అక్షతాని సమర్పయామి ఓం బలవికిరణాయ నమః పుష్పాన్ని సమర్పయామి ఓం నిధనపతయే నమః నిధనపదాంతికాయ నమః ఓం ఊర్ధ్వాయ నమః ఊర్ధ్వలింగాయ నమః ఓం హిరణ్యాయ నమః హిరణ్యలింగాయ నమః ఓం సువర్ణాయ నమః సువర్ణలింగాయ నమః ఓం దివ్యాయ నమః దివ్యలింగాయ నమః ఓం భవాయ నమః భవలింగాయ నమః ఓం శర్వాయ నమః శర్వలింగాయ నమః ఓం శివాయ నమః శివలింగాయ నమః ఓం జ్వలాయ నమః జ్వలలింగాయ నమః ఓం ఆత్మాయ నమః ఆత్మలింగాయ నమః ఓం పరమాయ నమః పరమలింగాయ నమః ఏతత్ సోమస్య సూర్య సర్వలింగస్థాపయతి పాణిమంత్రం పవిత్రం ఓం శివాయ నమః మహేశ్వరాయ నమః శంభవే నమః పినాకిలే నమః ఓం శశిశేఖరాయ నమః వామదేవాయ నమః విరూపాక్షాయ నమః ఓం కపర్ద్రే నమః నీలలోహితాయ నమః శంకరాయ నమః ఓం శూలపాణే నమః కట్వాయ నమః విష్ణువల్లభాయ నమః ఓం విష్ఠాయ నమః అంబికానాథాయ నమః శ్రీకంఠాయ నమః ఓం భక్తవత్సలాయ నమః భవాయ నమః శర్వాయ నమః త్రిలోకేశాయ నమః ఓం శితికంఠాయ నమః శివప్రియాయ నమః ఉగ్రాయ నమః కపాలాయ నమః ఓం కామారాయ నమః ఓం అంధకాసురశోధనాయ నమః ఓం గంగాధరాయ నమః ఓం లలాక్షాయ నమః కాళకాలాయ నమః కృపానదయే నమః భీమాయ నమః పరశుహస్తాయ నమః మృగపాణయే నమః ఓం జటాధరాయ నమః కైలాసవాసినే నమః కవచినే నమః కఠోరాయ నమః ఓం త్రిపురాంతకాయ నమః వృషాంకాయ నమః వృషభారూఢాయ నమః ఓం భస్మోద్దూలితవిగ్రహాయ నమః సమప్రియాయ నమః సురమయాయ నమః త్రయీమూర్తయే నమః అనీశ్వరాయ నమః సురజ్ఞాయ నమః స్వరజ్ఞాయ నమః ఓం పరమాత్మనే నమః సోమసూర్యాగ్నిలోచనాయ నమః హవిషే నమః యజ్ఞమయాయ నమః ఓం సోమాయ నమః పంచవక్త్రాయ నమః సదాశివాయ నమః విశ్వేశ్వరాయ నమః వీరభద్రాయ నమః గణనాథాయ నమః ప్రజాపతయే నమః ఓం హిరణరేశ నమః దుర్దర్శాయ నమః గిరీశాయ నమః గిరీశాయ నమః అనఘాయ నమః భుజంగభూషణాయ నమః ఓం భర్గాయ నమః గిరిధర్మణే నమః గిరిప్రియాయ నమః కృత్తివాసే నమః ఓం పురారాతయే నమః భగవతే నమః ప్రమదాధిపాయ నమః ఓం మృత్యుంజయాయ నమః సూక్ష్మతనవే నమః జగద్వ్యాపినే నమః జగద్గురవే నమః వ్యోమకేశాయ నమః మహాశయనజనకాయ నమః ఓం చారువిక్రమాయ నమః రుద్రాయ నమః భువతతయే నమః స్నానవే నమః ఐర్బుద్ధ్యాయ నమః దిగంబరాయ నమః అష్టమూర్తయే నమః అనేకాత్మనే నమః స్వాత్తికాయ నమః శుద్ధవిగ్రహాయ నమః శాశ్వతాయ నమః ఖండపరశవే నమః అజాయ నమః పాశవిమోచకాయ నమః ఓం మృడాయ నమః పశుపతయే నమః దేవాయ నమః మహాదేవాయ నమః అవ్యయ నమః హరయే నమః
पोषतन्त्रभिधे नमः अव्यग्राय नमः दक्षाध्वरहराय नमः हराय नमः ॐ भगनेत्रभिधे नमः अव्यक्ताय नमः सहस्राक्षाय नमः सहस्रपदे नमः अपवर्गप्रदाय नमः अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः आवाहदेवेभ्यो सर्वेभ्यो नमः नानाविधपरिमलपत्रपुष्पं समर्पयामि ॐ बलाय नमः धूपमाघ्रापयामि ॐ बलप्रबलाय नमः दीपं दर्शयामि उद्दीप्य जातवेदोपग्नमृतिं मम पशुगश्च मह्यमावहं जीवनं च दिशो दिशा ॐ धूर्वधूर्वन्तं धूर्वतयोऽस्मानं धूर्वतितं धूर्वयं वयं धूर्वामस्त्वं देवानामसि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ सर्वभूतदमनाय नमः नैवेद्यं भूर्भुवस्सुवः तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं त्वारुतेन परिषिञ्चामि अमृतमस्तु अमृतोपस्तरणमसि ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः मध्ये मध्ये पानीयं समर्पयामि अमृतापिधानमसि उत्तरापोषणं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ॐ मनोन्मनाय नमः ताम्बूलं समर्पयामि ताम्बूलश्रवणानन्तरं शुद्ध आचमनीयं समर्पयामि ॐ अघोरेभ्यो तघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ आर्द्रया रुद्रप्रदमानयेति श्रेष्ठो देवानां पतिरग्नियानां नक्षत्रमस्य हविषा विधेमां मानप्रजागुं रीरषण्मोतवीरान् हेति रुद्रस्य परिणो वृणक्तु आर्द्रा नक्षत्रं श्रुतागुं हविर्नः प्रमुञ्चमानो दुरितानि विश्वाम् अपागशगुं सन्नुदतामरातिम् ॐ मानो युगं चेज्जातवेदो गामस्वं पुरुषं जगतो अभिभ्रदग्न आगहि श्रिया मा परिपातयां सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीरासस्य या मुखे तया मासगुं सृजामसि कर्पूरमङ्गलनिराजनं समर्पयामि निराजनान्तरं शुद्ध आचमनीयं समर्पयामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् ॐ अग्निमीले पुरोहितै यज्ञसदेव मृत्युजं होताहारं रत्नदातम् ॐ अग्निमीले पुरोहितै यज्ञसदेव मृत्युजं होताहारं रत्नदातामम् ॐ ईशेत्वोर्जेत्वा वायवस्तोपायवस्तदेवो वः सवितार्प्रार्पयुतश्रेष्ठतमाय कर्मण आप्यायद्वमग्निया देवबाघमोर्जस्वती प्रजस्वती प्रजापतिरणमीवाम् अयक्ष्मा मावस्तेन ईशतमागशगुं सौरुद्धस्य हेतिः परिवो वृणक्तध्रुवाम् अस्मिन् गोपतौ स्यात बह्वीर्यजमानस्य पशून् पाहि ॐ अग्न आहि वीतये गृणानो हव्यदातये निहोता सस्य वर्हिषि ॐ सेन्नो देवीरविष्ठाय आपो भवन्तु पीतये शय्योरविश्रावन्तु नः मंत्रपुष्पं समर्पयामि ॐ ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो आत्मप्रदक्षिणनमस्काराणि समर्पयामि ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुनः पूजां करिष्ये पूजान्ते छत्रं धारयामि चामराभ्यां वीचयामि ॐ आशा आस्तेयं यजमानोऽसौ आयुराशा आस्ते
सुप्रजास्त्वमास आस्ते सजातवनस्यामास आस्ते उत्तरान् देवयज्ञामास आस्ते भूयो अविष्करणमास आस्ते दिव्यं धामास आस्ते विश्वं प्रियमास आस्ते यदनेन हविषास आस्ते ततस्यात् तदुद्यातु तदस्मै देवारासन्तां तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टं च वीतं च उभे च नो द्यावा पृथिवी अगुम् असस्पातां यः गतिर्वामस्येदं च नमो देवेभ्यः श्यामराभ्यां वीचयामि नृत्यं दर्शयामि गीतं श्रावयामि वाद्यं घोषयामि अश्व आरोहयामि गजारोहयामि वृषभारोहयामि समस्तराजोपचार देवोपचार भक्त्योपचार पूजां समर्पयामि साम्राज्यं भोज्यं स्वराज्यं वैराज्यं परमेष्टगुं राज्यं महाराज्यमाधिपत्यम् ॐ यस्य स्मृत्याचलामोक्त्या तपःपूजा क्रियादिषु न्यूनं सम्पूर्णतां यादि सद्यो वन्दे महेश्वरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु ते सर्वमयी देवी सर्वं देवीमयं जगतो अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम् ॐ सर्वमयी देवी सर्वं देवीमयं जगतो अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम् ॐ सर्वमयी देवी सर्वं देवीमयं जगतो अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरीम् अनया ध्यानावाहन सद्यो जात विधिना षोडशोपचार लघुन्यासपूर्वक महन्यासपूर्वक एकवर्द्राभिषेचनया भगवान् सर्वात्मकः श्री मल्लिकार्जुन स्वामी देवता सुप्रीता सुप्रसन्नो वरदो भवन्तु ये तत्फलं परमेश्वरार्पणमस्तु मम इष्टकाम्यार्थफलसिद्धिरस्तु ॐ आत्मात्मं गिरिजामतिः सहचरा प्राणा शरीरं गृहं पूजाते विषयोपभोगचिना निद्रा समाधिस्थितिः सञ्चारप्रदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं शम्भो तवाराधनं करचनकृतं वा कर्म वाक्कायजं वा श्रवणजं वा मनसं वा पराधं विहितमविहितं वा सर्वमेतक्षमस्व शिव शिव करुणाब्दे श्रीमहादेव शम्भो दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्त्यै स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखपरिहारिणिका त्वदन्या सर्वोपकारकरणाय सदादृचित्तां सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरीं एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् ॐ वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतपितरो वन्दे पार्वती परमेश्वरौ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः गोब्राह्मणेभ्यः सुमस्ति नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षदपर्जन्यः पृथिवी ससारणीं देशोऽयं क्षोभरहितो सज्जनाः सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतं सर्वे भागवताः सर्वे भक्ताः सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु ॐ शान्तिः शान्तिः शान्तिः।